कृष्णकान्तकामदो शिरसि देहिना कृष्ण श्रीकरप्रभो जनातिहन् कृष्ण वीरयोषिता निजजनस्मय कृष्ण धूम्सनस्मित जसके भवत् कृष्ण किङ्करी स्मरो जलरूपाणनं कृष्ण चारुदर्शय जगतदेहिना कृष्ण पापकर्षणं तृणचराडुभं कृष्ण श्रीनिकेतनम् परिपरापितं कृष्ण देवलाम्बुजो कृणुकुचेषुणः कृष्ण वृन्दिगुच्छयो मधुरया गिरा कृष्ण बन्धुवाख्यया बुधमनोज्ञया कृष्ण पुष्करेक्षणा मा कृष्ण वीरमुह्यति अदरसी धुना कृष्णाभाय स्वनः तव कथामृतं कृष्ण तप्तजीवनं कविभिरीडितं कृष्ण कल्पशापम् श्रवणमङ्गलं कृष्ण श्रीमदततो पुविगृह्णन्ति ते कृष्णां पूरिता जनाः प्रहसितं प्रिय कृष्ण प्रेमवीक्षणं विहरणच्छते कृष्ण ध्यानमङ्गलम् रगसि संवितो कृष्ण यागृति स्पृशः कोगणो मनः कृष्ण क्षोभयन्ति रहसि संविदो कृष्ण पशून् नलिनसुन्दरं कृष्णानाथदेवदम् शिरतृणाङ्कुरैः कृष्ण सिद्धतिथीनः कलिलतामणः कृष्ण कात्तगच्छति दिनपरीक्षये कृष्ण नीलकुत्तले वनरुहाणनं कृष्ण भद्रता गणरजस्वलं कृष्ण दर्शयन् मुहुः मनसि न स्मरं कृष्ण वीरयच्छसि रणतकामदं कृष्ण ब्रह्मजाचितं धरणिमण्डलं कृष्ण ध्येयमापति चरणपङ्कजं कृष्ण शन्तमं च ते रमणस्तनेषु कृष्ण अर्पयादिभं सुरतवधनं कृष्णाशोकनाशनं स्वरितमेरुणा कृष्णाशुष्टुचुम्बितम् इतरराग विस्मरणं नृणां वितरवीर्णाः तेरामृतम् अशुद्धियद्भवान् कृष्णाङ्घ्रिकानकं तुटियुगायते कृष्णा स्वामपश्यताम् तडं कृष्ण श्रीमुखं च ते जडौदीक्षता कृष्ण भक्ष्मदृशा सुधामयः कृष्णा भाद्रबान्धवान् अधिविलज्जते अन्त्यच्युतागतः विविधस्त्वव गीतमोहिताः हितवियोषितः कस्यचिन्निसि रहस्यसंविदं कृष्णाविच्छयोदयं प्रकटिताननं कृष्णा प्रेमवीक्षणम् श्रियो कृष्णावीक्षधामते मुहुरति स्पृहा कृष्णामुह्यते मनः भजमनौकसां कृष्णा व्यक्तिरङ्गते विजरहत्यलं कृष्णा विश्वमङ्गलम् निजवनक्षणः कृष्ण कौतुहात्मनां स्वजनहृदृजां कृष्णायन्निषूदनो यते सुजातचरणां भृगं स्तनेषु भीतास्तनैः प्रियधतीमहि कर्कशेषु तेनाटवीम् अटसि तद्यसतेन किं स्विते उपादिभिः भ्रमतिभिः भवतायुषा इति गोप्यः प्रकायन्त्यः प्रलपन् तश्च चित्रदारुऋतुः सुस्वरं राजन्ते कृष्णदर्शनलालस तस्माविरपुत्सूरिः स्मयमानमुकाम्बुजः पीताम्बरधरश्रग्भिः साक्षात् मन्मथः तद्विलोक्य